ദശകം ഏഴ് അഹല്യോദ്ധാരണ ഏഴാമത്തെ ദശകത്തിൽ അഹല്യമോക്ഷമാണ് പ്രതിപാദിക്കുന്നത് ഇന്ദ്രൻ്റെ ചതിമൂലം ഗൗതമ മഹർഷിയുടെ ശാപമേറ്റ അഹല്യ ശിലാരൂപത്തിൽ രാമന്റെ വരവും ശാപമോക്ഷവും കാത്തു കഴിയുമ്പോൾ ശ്രീരാമന്റെ പാദസ്പർശം അഹല്യക്ക് പുനർജന്മമേക്കി അഹല്യയെ സ്വീകരിക്കുവാൻ ആശ്രമത്തിൽ വന്നു ചേർന്ന ഗൗതമ മഹർഷി ശ്രീരാമന് അഹല്യയെപ്പോലെ ഗുണവതിയായ ഭാര്യയെ ലഭിക്കട്ടെ എന്ന് അനുഗ്രഹിച്ചു यात्वा दूरं निशिनिशमयन् कौशिकात् तत्प्रसूतिं तीर्त्वा शोणां त्रिदशतटिनीशीं निपश्यन् विशालाम् आप्त्वा तस्यां सुमतिनृपतेः सादरातिधेयीं विस्मेरो भूर्विजनमुपगम्याश्रमं गौतमीयम् कस्येहायं कथय भूतपूर्व कस्माद्धेतो रजनि विजनो वेति पृष्टस्त्वयैवम् आहस्माकस्मिकममलधीरात्मज सोधगाधेरारभ्यादेरतिमहदहल्येन्द्रयो साहसिक्यम् पुत्री जाता सरसिजभुवः काप्यहल्येत्यतुल्या सत्री पुत्री समजनितया तापसो गौतमाख्य सुत्रा मातां सुमनसमळीवोपभुज्यापयाद शप्त्वा पत्नीं शतमखमपि प्रावसत्तापसोऽस्माद् वृष्णो जातं वृषणपतनं मेषमुष्कत्वमद्धा धृष्णोर्जन्ये दशमुखसुताद् बन्धनं च स्मरान्ध्याद् अक्ष्णोः कस्याप्यविषयतनुर्वातभुग्गौतमुक्त्या तक्ष्णोतीह स्वमलमबला साष्मगुल्या त्व अस्मिन् काले यदिह घटते तत्पुरा वीक्ष्य बुद्ध्या त्वत्सान्निध्याद्विपदुपरतिस्तूदिता गौतमेन तद्भोरामक्षपयविपदं तादृशीमद्य तस्य यत्सामर्थ्याज्जनकहृदयश्लाघनीये हि तस्य आज्ञा मार्द्राक्षरगुरुपदामास्थयादाय शीर्ष्णा वैश्वामित्रीमिति मुनिजनैर्मानितः सानुजन्मा मन्दं मन्दं मलयगिरिजो मातरिष्वेव गत्वा दृष्ट्वा देवीं द्रुहिणतनयां सारं धृत्वा स्वकृतपसां धातृशिल्पस्वरूपा सारुन्धत्या सदृगपचितिं ते तनोदातिधेयी स्वैरं भर्त्राप्यजनिमिलिता तत्क्षणोपागतेन श्रीरम्भस्तोमथितजलधेरुत्थितेवाच्युतेन त्वत्पादाब्जद्वितयमहिमन्यद्भुतेनल्पेतरस्मिन् अभ्यायातैर्मुनिभिरपरैर्निर्भरं जल्प्यमाने सद्भार्यैवं तव च भवितेत्यब्रवीद्गौतमस्त्वाम् अभ्रादुर्व्यामपदतमिता पुष्पवृष्टिस्तदानी आपृच्छ्यामुं मुनि गौतमं कौशिको वाम् चाटुश्लोकौ कविरिवनवम् श्रावयिष्यन् स्फुरन्तौ आविश्यालोकयतमिथिलामात्मभूलोकतुल्याम् भूपश्चाथ प्रचुरकुतुकः प्रत्युदेति स्म सत्कृत्योभौ सह च मुनिना मध्येरध्यं मधुमनसिजौ मेनिरेवां कमन्य आत्तानन्दो जनकनृपतिश्चार्चयत्सत्यधर्मौ मूर्तौ तौ स्तं मुदतिशयदौ मादृशां सङ्गमेषा